सहस्रपाद सभौमिं विश्वतो वृत्वा अष्टदिशदशाङ्गुलं पुरुष एवेदगं सर्वं यद्बोधं यस्य भव्यं वृदामृतस्तेधानः व्यदन्नेनाधिरोदहि एतावानस्य महिमा अधोऽध्यायागुष्यपूरुषः पादो शेषा भवा पुनः साधनानवे तस्मात् विराटदायत विराजो अधिपूरुषः सजातो अष्टदिशरा पथ्यां त्रिशत्रोत्रादो तदा लोकान् कल्पयन् वेदाहमेवं पुरुषं महत्ताम् आदित्यवर्णं तमुषस्तु पारे सर्वाणि रूपाणि विजिष्यतीरः नामानि कृत्वा भगवन्तरास्ते धाता पुरस्ताद्धमुरा जहार चक्रप्रविद्वान् प्रतिरस्रः त्वमेवं विद्वान्नमृत इह भवति नान्यत्थन्ता अयनाय विद्यते यज्ञेन यज्ञवेदन्त देवाः स्थानि धर्माणि प्रथमान्यासन् ते हनागं महिमानजन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेवे च विद्महे विष्णुभक्ते च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णनक्षत्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेद ममावह तामहावह जातवेद लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो राज्योऽस्याः विद्धेयं पुरुषाणः पद्मप्रिये पद्मनिभहस्ते पद्मालये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोरकूले तत्त्वादमूलं मयि सन्निधत्वा ॐ महादेवे च विद्महे श्रीभूसख्ये च धीमहि तन्नो नीला प्रचोदयात् ॐ दुर्गादेवतायै नमः ॐ महासरस्वती